श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणाम् ब्रह्मणस्पतान शृण्वन्नोतिभिः सेदसाधनम् प्रणो देवी सरस्वती वाचेभिर्वाचिनीवते धीनामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः। हरिः ओम्। भ्रातरग्निं भ्रातरिन्द्रकं हवामहे भ्रातर्मित्रावरुणः भ्रातरश्विनः भ्रातर्षिसम्भूषणं ब्रह्मणस्पतिं भ्रातर्षितभगमुग्रगं हुवेमां भ्रातः सोमवतरुद्रगं हुवेमां वयं पुत्रमदिधैर्यो विदर्थात् आर्द्रश्चिद्ध्यं मन्यमानस्तुरश्चित् राजा चिद्ध्यं भगं भक्षेभ्यः भगप्रणेधर्भगः सत्यराजः भगेमान् धियमुत वदतन्नः भगप्रणोजने गोविरश्वैः भगप्रतिबर्हवन्तः स्यामः उतेदानीं भगवन्तः स्यामः उत प्रविद्धोदमध्येन्नः उतोदिता भगवन् सूर्यश्च वयं देवानागुं सुमतौ श्यामः भग एव भगवागुमस्तु देवाः तेन भयं भगवन्तः स्यामः तं तावगः सर्वहिज्यो हविमे क्षणो भगपुरहेताववेह समद्भरा योषसो नमन्था प्रतिघ्रावे वरुचये पदाय अर्वाचीर्णं वसुविधं वहन्नः रसमिवाश्वाभाजिनः वहन्तुर्अश्वावतेर्गौमतेर्नौषाशः वीरमतेर्सतमुच्छन्तु भद्राः धृतं दुहानागुं विश्वथप्रवीणाः यो ह्यं पादस्वस्तिभिः सदानः यो माग्नेर्भागिरगुं सन्तमता भागं शुगेर्षति अभागमग्ने तं कुरु मामग्नेर्भागिनं कुरु ॐ योपां पुष्पं वेदा पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रभावापां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवते एवं वेदा योपामायतनं वेदा आयतनवान् भवते अग्निर्वापामायतनम् आयतनवान् भवते योऽग्नेरायतनं वेद आयतनवान् भवते आपो वाग्नेरायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते वायुर्वापामायतनम् आयतनवान् भवते यो वायोरायतनं वेद आयतनवान् भवते आपो वै वायोरायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते असौ वै तपन्नपामायतनम् आयतनवान् भवते यो मुष्यतपदायतनं वेद आयतनवान् भवते आपो वा अमुष्यतपदायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवते चन्द्रमा वापामायतनम् आयतनवान् भवते यश्चन्द्रमसायतनं वेद आयतनवान् भवते चन्द्रमसायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते नक्षत्राणि वापामायतनम् आयतनवान् भवते
यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठते राजाधिराजाय प्रसीयसाहिने नमो वयं वै श्रवणाय कुर्महे कामान् कामकामाय वक्ष्यम् कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ न कर्मणा न प्रजया धनेरत्यागेनैके अमृतत्वमानशो हरेण नागं निहितं गुहायां बिभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसमुच्चितार्थात् सन्न्यासयोगात् ध्यतयः शुद्धसत्त्वाः ये ब्रह्मलोके उपरान्तकाले परामृतात् परिमुच्यन्ते सर्वे सख्रं विभावं परमेश्वभूतं यत्पुण्डरीकं भुरमध्यसग्रस्तम् तत्रापि दघ्रं गगनं विशोघस्तस्मिन् यदन्तः तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्य महेश्वरः ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहैः ॐ शान्तिः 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 श्रीगुरुभ्यो नमः हरिः ओम् गणेश शरणं शरणं गणेश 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 गणेश शरणं
शङ्करी त्रिलोकपालिनी जगदीश्वरी भस्मभूषिताङ्गताय भस्मभूषिताङ्गताय चन्द्रभूषणा भस्मभूषिताङ्गताय त्रिशूलधारी साई शङ्करा त्रिशूलधारी साई शङ्करा रामगान प्रियकरा साई शङ्करा हर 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 शिव शम्भो नटन शेखरा शिव शम्भो श्रीवास साई देव साई शङ्करा त्रिशूलधारी साई गोविंद हरि गोपाल हरि आधार हरि गोविंदा गोविंद हरि गोपाल हरि आधार हरि गोविंदा गोविंद हरि गोपाल हरि आधार हरि गोविंदा
राधारमण हरि गोविंद हर शिव शंकर भोलेनाथ गिरधिपुरीश्वर साईनाथ हर शिव शंकर भोलेनाथ गिरिपुरीश्वर साईनाथ हर शिव शंकर भोलेनाथ गिरधिपुरीश्वर साईनाथ शिव शंकर भोलेनाथ गिरिपुरीश्वर साईनाथ शिव शिव शंकर भोलेनाथ गिरधिपुरीश्वर నారాయణ హరి నారాయణ హరి నారాయణ వేద పారాయణ
शांति समस्त लोक सुखिनो भवन्तु समस्त लोक सुखिनो भवन्तु समस्त लोक सुखिनो भवन्तु शांति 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 जय बोलो भगवान श्री सत्य साई बाबा जी की।